गणेशपुराणम् उपासनाखण्ड षट्सप्ततितमोऽध्यायः। दूर्वापुत्रशधस्य कथा चतुर्थीव्रतस्य दूर्वाणाम्नश्च महिमा। दूतावोचुः गौण्ढेतु विषये गौडनगरे भूत्पुरा द्विजः तपस्वी ज्ञानवान् प्राज्ञो देवब्राह्मणपूजकः। तस्य पुत्रो यमजनी जननी चास्य शाकिनी। यस्य पत्नी तु सावित्रीव पतिव्रता। एकपुत्र स्नेहवशात् अलङ्कारैरलङ्कृतः अत्यंत सुंदरतरो रते भर्तेव शोभते। तन्माता पितरौ तस्य वियोगं नीच तक्षणम्। सत्तु यौवनमापन्नो निज भार्यां विहायतां। परदाररतो नित्यं परनिन्दापरायणः। अभवत् पापनिष्ठश्च पितृवाक्यावमर्दनः। एकदा नगरे तस्मिन् वेश्या नरविमोहिनी। आगता गतमना यच्चक्रे सौ शृणुष्वतत्। स्वालङ्कारान् पेटिकायां निष्कास्यास्तापयद्बलात्। मातापित्रो समक्षं च पश्चाच्चौर्यं पुनश्च तान्। वेश्यायै प्रतिपाद्यै तांश्चिक्रीड शुभ्रोषं तया। हित्वेन्द्रियार्थान् सकलान् सुगन्धद्रव्यसंयुतः। तदेकनिष्ठसञ्जातो योगी ब्रह्मा परो यथा। कामाग्नि विह्वलश्चासीत् क्षिभो मध्ये बलाद्यथा। पिता तु खेदसम्पन्नः क्षुत्रोङ्भ्यां परिवर्जितः। विलोकयामास सुतं नगरे प्रतिमन्दिरम्। अलब्धदर्शनस्तस्य श्वासोच्छ्वासपरायणः। निशीते स्वप्रियां प्राह बुधपुत्रो गतक्वणो। विना तेन वृथा गेहं विना दीपं यथा निशि। विना जलं वृथा वापि विना पत्यं यथा बलाम्। कदा नो दर्शनं तस्य भविता प्राणरक्षकम्। शाकिन्युवाच क्षुधा तृषा परिश्रान्ता चिन्ताशोकसमन्विता। तिष्ठामि नाथ नो जाने क्व गतप्रियबालकः। यदि मे दर्शनं तस्य स्याज्जीवामि न चान्यथा। पुनश्च चालधूर्वस्य यष्टिमादाय मुष्टिना। यं यं पश्यति मार्गेऽस्मिन् तं तं पृच्छति चात्मजम्। यदा श्रान्त क्षुधाक्रान्तस्तदा भ्रान्तश्च सोऽभवत्। अनिवृद्धो महाभीमो नाम्ना भीमोऽन्त्यवर्णजः। सत्तेन पृष्टस्तनयं तेनाप्युक्तं परं स्फुटम्। भीमोवाच वेश्या गृहीते तनयो बुधोऽसौ। बुधः सुखं क्रोडते कामसक्तः।
कस्यात्मजो का जननी पिता वा वृथैव खेदं कुरुषे द्विजेन्द्र। दूर्वाच कथं मम सुतो जातो वेश्यायां निरतो बुधः तस्य गृहं जगामाशो दृष्टवांस्तत्र तं सुतम् उन्मत्तं मदीरासक्तं नयनं मदविह्वलम् पिता दधारतं हस्ते रुषा शिक्षापयत्सुतम् त्वत्तकण्टकवृक्षोऽयं पाषाणो वा मथोऽधिकः कथं न त्यजसे प्राणान् किस्यात्तैर्जीवितं खल। ब्रह्मोवाच पितृवाक्यं समाकर्ण्ये रोषाविष्टो बुधः सुतः तलप्रहारं तण्डेस्ये दत्तवान् पितुरेव सः उक्तवान् कृमिकीटादि साधारण मुखे कथं कृतवानसि मे विघ्नं क्रीडाकालेन राधमा। अकस्मात् काकस्य शक्रोत पतितं मयि वा कथम् अकस्मात् काकस्य शकृत पतितं मयि वा कथम् पुनर्लत्ताप्रहारेण प्राणांस्तस्य गृहीतवान् पित्रा प्राणेषु त्यक्तेषु हरेश्वरेति सोऽवदत् ननन्दस्य सुतपादे बद्ध्वा तं दूरतोक्षिपत्। मधु पीत्वा पुनरेमे वेश्यया स यथेच्छकम् प्रातर्जगाम स्वगृहं ददर्श जननी च तम् आलिलिङ्ग सुतं हर्षात् स्नेहस्नुत पयोधरा भभाण क्व गताश्चासि क्व स्थितः किं कृतं त्वया वद मे विस्तराद्वत्स पिता ते दुःखितो भृशम् अहं चापि निरारा निर्जला निशी जागृति प्रतीक्षमाणा वत्सत्वां पितान्वेष्टुं गतश्चिरात् गच्छ त्वं पितरं द्रष्टुम् इत्युवाच पुनः पुनः। तया ज्ञप्तमिति क्रोधात् शुष्ककाष्ठेन तां सुतः ताडयामास शिरसि पतिता सा धरातले निश्चेतनां परिज्ञाये बुद्ध्वा पाशेक्षिपद्बहिः स्वयं वेश्य गृहं गत्वा चिक्रीड भृशहर्षितः ददहुस्ते जनासन्तो दम्पती स्वस्वकाष्ठतः न शास्ति राजा दण्ड्यं तं ब्राह्मणत्वा द्विजाधमम् पुनर्गृहागतं तं तु पत्नीवाक्यं शनैर्जगाम। सावित्री उवाच प्राणनाथ वदाम्येकं तच्छृणुष्व महामते अतिख्यातेति विमले वर्णे जन्म भवादृशाम् आचारश्चान्यथा दुष्टस्त्यक्तव्य स विवेकतः इह लोके तु तत्कार्यं येन सौख्यं परे भवेत् पूर्वे वयसि तत्कार्यं येन शम्बार्धके भवेत् अष्टमासेषु तत्कुर्यात् येन वर्षासु शम्भवेत् दिवसे कर्म तत्कार्यं येन रात्रौ सुखं भवेत् पितुप्रीतत्वाद्
पितृत्वाद्राजापि पितुप्रीतत्वाद्राजापि ब्राह्मणत्वात् क्षमत्यसा सर्वावयव सम्पूर्णां सुन्दरामनुसारिणीं त्यक्त्वा मां धर्मपत्नीं त्वं वेश्यायां निरतः कथं लोको निन्दति सर्वत्र भयात् त्वां न वदत्यसो स मां जन प्रतिब्रूते पतिस्ते कीदृशशुभे लज्जयाधो मुखी प्राणां त्यक्तोमीहेतदैव च यथेष्टं चेन्मया सार्धं रमते हर्निशम्पते न कोऽपि किञ्चित् ब्रूयात् त्वां दोषो वा न भवेन्महान् हितं चेत् कुरु मद्वाक्यं त्यक्त्वा तां स्वविवेकतः अज्ञानाद्वा प्रमादाद्वा कृतं कर्म त्यजेद्बुधः इदं कृतं ममैव स्यात् इष्टं नैव कृतं यदि अनिष्टं सर्वथा मे स्यात् तन्न कार्यं विनिश्चयात् अन्यथा कुर्वतः पुंस इह लोको न वा परः इति स्त्रिया वाक्यबाणैर्बुधो विद्धो हि मर्मसु रोषाविष्टो महाक्रूरो जगाद प्रज्वलन्निव बुध उवाच निर्लज्जे निष्ठुरे प्रौढे दुष्टे रुष्टे मयि स्फुटम् गमिष्यासि गतिं तां त्वं यथा तौ पितरौ गता सावित्री उवाच येन पित्रोर्णमर्यादा शिक्षित्रोश्च स्वतन्त्रयोः रक्षिता तत् विपरीतां समां त्राता कथं भवेत् भर्तृहस्तान् मृतिश्रेयः परत्रेह च सा तु स्त्रियाः ब्रह्मोवाच एवं ब्रुवन्त्यां पत्न्यां स धम्मिल्लं सहसाग्रहीत् काष्ठैर्लोष्टैर्मुष्टिभिश्च पाषाणैस्तामताडयत् सा रामं भर्तृरूपेण सस्मार पूर्वपुण्यतः प्राणांस्तत्याज सहसा भिन्नामर्मसो तेन स्वर्गं गत्वा दिव्यदेहा बुभुजे परमं सुखम् आकृष्य चरणे तां स चिक्षेप दूरतो निशि निरङ्कुशो हर्षयुतो रेमे वेश्या समन्वितः त्वदर्थं नाशिता सर्वे बुधस्तामिति सोऽब्रवीत् ततो बहु गते काले बुधोगात् कालभैर्गृहम् तस्मिन् स्नातुं गते दुष्टो भार्यां तस्याग्रहीत् कचे अत्यन्तं सुन्दरतराम् आलिलिङ्ग चुचुम्ब च निःशङ्कं शयने नीत्वा ममर्द कुचमण्डलीं रेमे तया यथेष्टं स ततः सा तं शशापः सुलभोवाच कथं नाम कृतं दुष्टं पितृभ्यां सुलभेति मे अहं ते सुलभा जाता दुष्टबुद्धे नराधम स्नातुं गते भर्तरि मे कालभौ मुनिपुङ्गवे बलात्कारो मयि कृत दुष्टकुष्टे भविष्यसि जन्मान्तरे ते नामापि न गृह्णीया जनः क्वचित् ब्रह्मोवाच
ततो भीतो ययो वेश्य गृहमेव बुधः पुनः रेमेत्तया सुरां पीत्वा न किञ्चित् अपि चिन्तयन् एवं दुष्टानि कर्माणि वक्तव्यानि कथं मया पुण्यक्षयो भवेत्तस्य परदोषं य ईरयेत् सकालान् निधनं प्राप्तो दूतैर्नीतो यमालयम् यमेनोक्तं किमानीतो नियतां नरकेष्ययम् यमवाक्यं समाकर्ण्य दूतानिन्युस्तदैवतम् चिक्षिपुर्नरके तावत् यावदाभूत् सम्प्लवम् भुक्तभोगस वैश्यस्य गृहे जन्म समाप्तवान् ऋषिपत्न्या स शापेन कुष्ठिजातो भृशं तदा पितृः मातृः स्त्रीः मद्यपि गुरुतल्पगः तस्य संस्पर्शनादेव सचैलं स्नानमाचरेत् नामाप्येतस्य न ग्राह्यं महादोषकरं यतः एतदृशोऽयं दुष्टात्मा यदा त्यक्तम् इतस्तदा विमानं यास्यते चोर्ध्वं नूनं नास्त्यत्र संशयः ब्रह्मोवाच श्रुत्वेथं वचनं तेषां दूतानां भृशकम्पितः शूरसेन उवाचैतान् न मया ज्ञायि दुष्कृतम् पुनरुत्थाय राजासो प्रणनाम भृशातुरः प्रागतान् देवदूतान् स कृपां कृत्वा वदन्तु मे उपायमस्य दुष्टस्य सर्वदोषापनुत्तये दूतावोचो उत्तिष्ठोत्तिष्ठ नृपते ब्रूमो दोषापनुत्तये उपायं राजशार्दूल शृणुष्वैकमना भव गणेशस्य भवेन्नाम यत्ख्यातं चतुरक्षरम् जपत्तत्कर्णरन्ध्रेस्य सर्वदोषक्षयो भवेत् उदये दीननाथस्य यथा सर्वथमक्षयः नान्योपायेऽधिकारोऽस्य यतो नामैव जप्यताम् ब्रह्मोवाच शूरसेनो दूतवाक्या जयपूर्वं जजापः त्रिवारं वैश्यकर्णे तु नाम यच्चतुरक्षरम् गजाननेति श्रुत्वैव दिव्यदेहो भवच्च सः भासयन्स्तेजसा सर्वम् अरुणो भुवनं यथा सर्वपापक्षये जाते नामश्रवणमात्रतः दीपयन् सर्वदिग्देशान् विमानं चाद्यरोहत तद्विमानं क्षणाद्दूतैः सर्वलोकसमन्वितम् नीतं वैनायकं धाम विघ्नराज्यस्य शासनात् इति सर्वं समाख्यातं यत् पृष्टं त्वया नघ महापुण्यं च संकष्टचतुर्थीव्रतमुत्तमम् धर्म्यं यशस्यमायुष्यं श्रवणात् सर्वसिद्धिदम् सर्वपीडाप्रशमनं सर्वं विघ्नविनाशनम् दूर्वानाम प्रभावश्च किमन्यच्छ्रोतुमिच्छसि दूर्वानाम प्रभावश्च किमन्यच्छ्रोतुमिच्छसि इति श्रीगणेशपुराण उपासनाखण्डे 670तमोऽध्यायः।